द्वितीयं दृष्टान्तम् अस्मिन् प्रार्थनासत्रे वयं भारतदेशस्य वीरसैनिकानां साहस पराक्रम बलिदानानि च श्रद्धया स्तौमः। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथै न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगा। अस्माकं जीवने विचाराणाम् अत्यधिकं महत्त्वं भवति। शुभ विचारी जीवनम् उत्कर्षं भवति, अशुभ विचारी जीवनं पतनं भवति। अतः एकेन सुविचारेण सह आगच्छति वेदांत भ्राताजी। ओम नमो नमः। अहं वेदान्तः भवतां सर्वेषां समक्षे एकेन सुविचारेण सह प्रस्तुतोऽस्मि। सुविचारः अस्ति उत्तिष्ठ भारत तेजस्वी भव, उत्तिष्ठ भारत तेजस्वी भव, शत्रून् निवार्य जय प्राप्ते यतस्व, धैर्यं परं बलं लोके येन राष्ट्रं समुद्धृतं, येन राष्ट्रं समुद्धृतं। अर्थात उठो भारत तेजस्वी बनो, शत्रु का सर्वनाश करो। धैर्य ही इस जीवन में सबसे बड़ा बल है जिससे यह देश समृद्ध है। अहं पुनः वदामि उत्तिष्ठ भारत तेजस्वी भव, उत्तिष्ठ भारत तेजस्वी भव, शत्रून् निवार्य जय प्राप्ते यतस्व, धैर्यं परं बलं लोके येन राष्ट्रं समुद्धृतं, येन राष्ट्रं समुद्धृतं। धन्यवादः। भवतां दिनं शुभं मंगलं देशभक्तिमयं च भूयात्। धन्यवादः भ्राताजी। जननी जन्मभूमिश्च स्वर्गादपि गर्यसि, अर्थात हमारी माँ और मातृभूमि ही स्वर्ग से भी बढ़कर है। अत्र तत्र सर्वदा सर्वत्र विविधाः घटनाः भवन्ति। अधुना अहं देश विदेशस्य गतिविधिभिम् अवबोधनाय आह्वयामि आदित्यः अविरलः च भ्रातरौ। ओम नमो नमः। अद्य अहम् आदित्यः मम सहपाठी अविरलेन सह केचन समाचारैः सह प्रस्तुतोऽस्मः। केचन अन्तर्राष्ट्रीय समाचाराः। फ्रांस देशस्य राष्ट्रपति सितंबर मासे संयुक्त राष्ट्र संघस्य महासभायाम् उक्तवान् यत् फ्रांस देशः अधिकारितया फ्लेटिना राज्यस्य मान्यतां दास्यति। फिलीपीन् देशे जलप्लावनेन भूस्खलनेन 12 जनाः मृताः तथा 27 लक्षणं जनाः निकासिताः सन्ति। केचन राष्ट्रीय समाचाराः। जल शक्ति मंत्री गंगायाः पर्यावरण प्रवाह वर्धनार्थं व्यापक कार्य योजनायाः आह्वानं करोति। मुख्यमंत्री देवेंद्र फडणवीसः उक्तवान् भारत यूके मुक्तव्यापार समझौते नूतनावकाशान् उद्घाटयिष्यन्ति। केचन क्रीडा समाचाराः। महिला क्रिकेट श्रृंखलायाः निर्णायक अन्तिमे एकादिवसीय क्रीडायां भारतेन इंग्लैंड देशस्य कृते 319 रनस्य लक्ष्यं निर्धारितम्। चाइना ओपन बैडमिंटन प्रतियोगितायां क्वार्टर फाइनल मध्ये सात्विकः चिरागः च गतवन्तः। धन्यवादः। भवतां दिनं शुभं मंगलं देशभक्तिमयं च भूयात्। धन्यवादः भ्रातरौ। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्, तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। अर्थात हे पार्थ, अगर तू युद्ध में मृत्यु को प्राप्त हुआ तो तू स्वर्ग को प्राप्त होगा, और यदि तू युद्ध में संग्राम में विजयी होकर आया तो तुझे पृथ्वी का राज्य भोगना होगा। इसलिए हे अर्जुन, तू युद्ध के लिए निश्चय करके खड़ा हो जा। भवतां सर्वेषां बुद्धिं तीव्रं कारयितुं ज्ञानवर्धक भाषणेन सह आकारयामि। आदित्यः चिरागः च भ्रातरौ। ओम नमो नमः। अहं चिरागः मम सहपाठी आदित्येन सह एकेन भाषणेन सह उपस्थितौ स्वः। ऑपरेशन सिंदूरं भारतीय सेनायाः 2024-2025 तम वर्षयोः आरब्धम्। अस्य उद्देश्यं सीमावर्ती क्षेत्रे आतंकवादी स्थाननाशनम् आसीत्। अस्य अभियानं विशेषतः उत्तर पूर्वी सीमायाम् आसीत्। सिन्दूरः त्यागस्य शौर्यस्य च प्रतीकः अस्ति। अभियानं 45 दिनपर्यन्तम् अपि चलितम्। वीरैः सह निरीक्षणं कृतम्। अरण्येषु
आतंकवादी शिबिराणि अपि विनाशितानि समग्रे अभियान काले शतकम् अधिक घातक शस्त्र संग्रहम् अपहृतम् भारतीय डिफेंस रिसर्च प्रयोगशालाया उपकरणानि प्रथमवारं युद्धकाले प्रयुक्तानि स्थानीय जनसमुदायस्य विश्वासः सेना प्राप्तवती सीमावर्ती ग्रामेषु नूतन रक्षा प्रबन्धः स्थाप्यः विश्वमञ्चे भारतस्य साहसशक्ति प्रदर्शिता अभियानस्य योजना 6 मासपर्यन्तं गोपनीयं रक्षिता वायुसैन्यस्य विशेष आकाशपथरक्षणं कृतम् धन्यवादः भवतां दिनं शुभं मङ्गलं च भूयात्। धन्यवादः भ्रातरौ। यः सुधर्मे स्थितः शूरः राष्ट्ररक्षणार्थमुद्यतः स एव लोके पूज्यो वै भारतस्य महात्मनः। यथा प्रकाशम् अन्धकारं नष्टं करोति तथैव ज्ञानमपि अज्ञानं नष्टं करोति। अतः एकेन प्रश्नावल्या सह अहम् आकारयामि आयुष्मानः भ्राताजी। ओम नमो नमः। अद्य अहम् आयुष्मानः भवतां सर्वेषां समक्षे एकेन प्रश्नावल्या सह उपस्थितोऽस्मि। मम प्रथमः प्रश्नः अस्ति ऑपरेशन सिन्दूरस्य किम् उद्देश्यम्? कोऽपि जानाति वा? अहं पुनः पृच्छामि ऑपरेशन सिन्दूरस्य किम् उद्देश्यम्? इयमपि न जानाति? कथं भारतीय भवान् सर्वेषाम्? अहम् आचार्यः च एतत् प्रश्नं पृच्छामि। जी भ्राताजी? न अर्थपूर्णम्। कोऽपि पूर्णम् उत्तरं जानाति? सम्यक् उत्तरमस्ति आतंकवादी स्थानानि नाशम्। मम द्वितीयः प्रश्नः अस्ति ऑपरेशन सिन्दूरं कस्यां दिशि अभवत्? प्रयासं करू। आं भ्राताजी? भारत देशे न दिशि। अहं पुनः पृच्छामि ऑपरेशन सिन्दूरः कस्यां दिशि अभवत्? सम्यक् उत्तरमस्ति उत्तर-पूर्व दिशि। मम तृतीयः प्रश्नः अस्ति का सेना अस्मिन् अभियाने सम्मिलितम् आसीत्? आं भवतां सर्वेषाम् उत्तरं सम्यक् अस्ति। सम्यक् उत्तरमस्ति वायुसेना थलसेना च। मम चतुर्थः प्रश्नः अस्ति सिन्दूर शब्दस्य को अर्थः? पूर्णम् उत्तरं दाय। जानाति? अर्थपूर्णमस्ति। पूर्णं जानाति कोऽपि? आम् भवतीनां सर्वासाम् उत्तरं सम्यक् अस्ति। सम्यक् उत्तरमस्ति शौर्यस्य वीर्यस्य त्यागस्य च प्रतीकम्। मम पञ्चमः एवं अन्तिमः प्रश्नः अस्ति ऑपरेशन सिन्दूरेण कति आतंकवादी स्थानानि नाशम् अभवत्? ऑपरेशन सिन्दूरं कति आतंकवादी स्थानानि नाशम् अभवत्? क्षेत्राणि न स्थानानि। प्रयासं करू। इयमपि न जानाति? महोदाश्चर्यस्य विषयः अस्ति। भारतीय अस्ति न भवान् सर्वेषां? तथापि न जानाति? सम्यक् उत्तरमस्ति 5000 धन्यवादः। भवतां सर्वेषां दिनं ज्ञानमयं भक्तिमयं देशसेवामयं च भूयात्। धन्यवादः भ्राताजी। अधुना अहम् एकेन मधुरेण गीतं गातुम् आह्वयामि मम कक्षायाः मञ्चोपस्थिताः सर्वे छात्राः।
नाम नहीं एक जश्न है भारत, है जीत की आदत, ऐसा उधर दुश्मन भी सलामी दे। सूरज हम तेरे उजाले, तुझसे जुदा नहीं होने वाले, आखिर हम सब सफर में होंगे। जो नस नस में है, नस में है, दिल थाम के हिंदुस्तान बोले। सुजलाम सुफलाम मलयज शीतलाम शस्य श्यामलाम वंदे मातरम। सुजलाम सुफलाम मलयज शीतलाम शस्य श्यामलाम वंदे मातरम। सुजलाम सुफलाम मलयज शीतलाम शस्य श्यामलाम वंदे मातरम। भारत माता की धन्यवाद।